नमो अयंताणं नमो सिद्धां नमो अय्यं नमो वैष्णवसामं ईश्वर पंचकार सर्व पाप प्रणाश मंगलं च सर्वे परमं हमे मंगलम्। ओम संकरं पासं पासं दन्नामि कम्मगणमुखं विसहरविसीनासं मंगलकराणावासं विसरपुलिकमतं कंठे धारी जोशयामणु प्रस्तुतं सर्वमेतत् यात्राया तिरुवनगुरोरार्हतामतिभाजन् तेषां शान्तिः भवतु भवता मर्हदाति प्रभावा दारोग्यसीदुतिमतिकरी मेसविघ्नोसहेतु। वो भव्यलोका ये भरतैरावतरिते संभावना समस्तसिद्धिकृतं जन्मन्यासन प्रथम पानकर्मविज्ञान विघ्नाय सौधर्माधिपति सुगोसा घंटा चाननंतर सकुसरासते सहस्रांत संयुक्तर्कं गृहीत्वा गत्वा कंकाक्षी बीजजन्माभिषेक शांति मुक्तस्य तत्त्वं उदाहरणं श्रुत्वा इति पवजने ससमिति स्नातकमे स्नातकमे शांतिं घोषयामि तत्पूजा यात्रा स्नातक वस्त्रतम इति उक्ता प्रणतम निशमितां निशमितां स्वाहा। ओम पुण्यः पुण्यः प्रियंता प्रियंता भगवंतो सर्वसर्व त्रिलोकनाथ त्रिलोकमेका त्रिलोक पूजा त्रिलोकेश्वरा त्रिलोकोद्योतकरा। ओम ऋषभ जित संभव अभिनंदन सुंती पद्म सुभाष चंद्र सुविधि शीतल सेव वासुपूज्य विमल अनंत धर्म शांति कुंथवरवणी मुनिसन नामी देवी पार्श्व वंदमाना जरा सावधान भवन्तु स्वाहा। ओम मुनि मुनि प्रतिमुनि वृक्ष काम सुमार्गे सुरक्षन्तु नित्यं स्वाहा। ओम ह्रीं श्री धृति मति कीर्ति कांति बुद्धि लक्ष्मी मेघा विद्या साधु वैष्णवी श्रीसु सुहृन्नामने तुते जिनेन्द्र। ओम रोहिणी प्रज्ञप्ति प्रसंक्रा प्रकृषि अपरिचक्रा पुष्टता काली महाकाली गौरी गांधारी सर्वत्र महाजन मान्यमेर रक्षोत्तमांसि मावासी षोडश विद्याधि रक्षतो नित्यं स्वाहा। ओम आचार्य पाद्य प्रभुति चातुर्वर्ण्य सिद्धि समस्त शांति भवतु तुष्टि भवतु पुष्टि भवतु। ओम ग्रहश्चंद्र सूर्यकारक बुध बृहस्पति शुक्र शनिश्चर राहु केतु सहित सर्वपाल सोम यम वरुण कुबेर वासवादित्य संविधान ये चंद्र ग्राम देवता सर्वे प्रियंता प्रियंता पक्षी गोष्ठ गोष्ठकारागर प्रदेश भवन्तु स्वाहा। ओम पुत्र मित्र भ्रातृ क्रत्र सुहृत् स्वजन संबंधी बंधुवत सहित ही तिचावन प्रवत कारणस्य भूमंडलाय निवासी साधु साधु श्रावकरणं रोग उपसर्ग व्याधि दुःख दुःख उपशमनाय शांति भवतु। ओम तुष्टि पुष्टि वृद्धि वृद्धि मंगल साधना भवतानि पापानि स्वामित्वयुतानि शुक्रात्मनामुखा भवन्तु स्वाहा। श्रीमते शांतिनाथ नमः शांति विदायिने त्रैलोक्य साम्राज्ञ मुकुटाभ्यर्चिताने शांति शांति करसेवा शांति दिस्तु मे गुरु शांति सदा तेषां येषां शांति गृहे गृहे। उन्मुष्ट रिष्ट दुष्ट ग्रहगति दुःस्वप्न दग्धतानि संपादित संपन्नामन्यन्ते शांति। श्री संघ जगत जगत रामचंद्र सदीशा भौतिक पुण्य मुख्यालय व्यान व्यान शांति। श्री श्रवण संघ से शांति भवतु। श्री जनपदानां शांति भवतु। श्री राजाधिपनां शांति भवतु। श्री गोष्ठिकानां शांति भवतु। श्री राजसमीक्षाणां शांति भवतु। श्री पौरमुख्यानां शांति भवतु। श्री पौरजनस्य शांति भवतु। श्री ब्रह्मलोकस्य शांति भवतु। ओम स्वाहा ओम स्वाहा ओम श्री पार्श्वनाथाय स्वाहा। ईशां शांति प्रतिष्ठा यात्रा स्नात्रा दर्शन शांति कृत्वा कुंकुम चंदन कपूरा गुरु धूप वास सुवांजलि समेत स्नात जल स्वीकाय श्री संत समेत शुचि शुचि वपु। पुष्प वस्त्र चन्दन वर्णाकृत पुष्पमाला कृत्वा शान्ति घोषित शान्ति पाणिरस्तकिलास्तव्यमिति नृत्यन्ति नृत्यं मणिपुष्पवर्ष सृजन्ति गायन्ति च मङ्गलानि स्तोत्राणि गोत्राणि पठन्ति मन्त्रा कल्याणवायोहिनाभिषेके शिवमस्तु सर्वजगता परहितगीता भवन्तु मुक्तिगणा दोषामयातु नाशं सर्वत्र सुखी भवन्तु लोकाः। अहं माया शिवा देवी तुम अम्ब शिवं तुम शिवं शिव शिवं शिवं भवन्तु स्वाहा। उपसर्गावश्यन्ति छिद्यन्ति विघ्नबलय मनप्रसन्नतामिति पूज्यमानी गिरीशय सर्वमंगलमंगलं सर्वकल्याणकारकं प्रदानं सर्वधर्माणं जैनं जयति शासनं जैनं जयति शासनं जैनं जयति शासनं।